अम्मे नारायणा देवी नारायणा लक्ष्मी नारायणा भद्रे नारायणा अम्मे नारायणा देवी नारायणा लक्ष्मी नारायणा भद्रे नारायणा। देवी नारायणीयं दशकं 10 शक्तिप्रदानम्। ततो विमानादज विष्णुरुद्राः त्वद्गोपुरद्वार्यवरुह्य सद्यः स्त्रियः कृता देवि तवेच्छयैव सविस्मयास्त्वान्निकटं समीयुः कृतप्रणामास्तव पादयुग्मनखेषु विश्वं प्रतिबिम्बितन्ते विलोक्य साश्चर्यममोघिवाग्भिः पृथक् पृथक् तुष्टुवुरम्बिके त्वां नुतिप्रसन्ना निजसर्गशक्तिं महासरस्वत्यभिधामजाय रक्षार्थशक्तिं हरये महालक्ष्माख्याञ्चलीला निरते ददाथ गौरीं महाकाल्यबिधाञ्च दत्त्वा संहारशक्तिं गिरिशाय मातः नवाक्षरं मन्त्रमुदीरयन्ती बद्धाञ्जलिं स्तान् स्मितपूर्वमात्थ ब्रह्मान् हरे रुद्रमदीयशक्तित्रयेण दत्तेन सुखं भवन्तः ब्रह्माण्डसर्गस्थितिसंहृतिश्च कुर्वन्तु मे शासनया विनीताः मान्या भवद्भिः खलु शक्तयो मे स्यात्शक्तिहीनं सकलं विनिन्द्यं स्मरेत मां स्वन्ततमेव मुक्त्वा प्रस्थापयामासिथतां स्त्रीमूर्तीन् नत्वा त्रयस्ते भवतीं निवृत्ताः पुंस्त्वं गता आरुरुहुर्विमानं सद्यस्थिरोत्थाः ससुधा समुद्रो द्वीपो विमानश्च तिरो बभूवुः एकार्णवे पङ्कजसन्निधौ च हतासुरे ते खलु तस्थिवांसः दृष्टन्नु सत्यं किमु बुद्धिमोहः स्वप्नो नु किं वेति च न व्यजानन् ततस्त्रयस्ते खलु सत्यलोकः वैकुण्ठकैलासकृताधिवासाः ब्रह्माण्डसृष्ट्यादिषु दत्तचित्ताः त्वां सर्वशक्तामभजन्त देवी सुधासमुद्रं तरलोर्मिमालं स्थानं मणिद्वीपमनोपमन्ते मञ्चे निषण्णां भवतीं च चित्ते पश्यामि ते देवि नमः प्रसीद त्वमेवाघभावा धृता सत्यवादिन्या जाता जिता क्रोधनात् क्रोधनिष्ठा इडा पिङ्गळा त्वं सुषुम्ना च नाडी नमस्ते जगत्तारिणि त्राहि दुर्गे सर्वमङ्गलमाङ्गल्ये शिवे सर्वार्थसाधिके शरण्ये त्र्यम्बके गौरि नारायणि नमोऽस्तु ते। जय आदिपराशक्ति की जय।